श्रीमद् वाल्मीकि रामायणं सुंदरकांडं द्वितीयः सर्गः रक्षोगण परिरक्षित लंकाया दुष्प्रवेशत्वं विचिन्त्य विचिन्त्यन् हनुमान देहं संकोचयन् चंद्रोदय समये तां प्रविवेश ससागर मना दृश्यम अतिक्रम्य महाबलः त्रिकूटस्य तटे लंकां स्थितस्वस्थो ददर्शः ततः पादपमुक्तेन पुष्पवर्षेण वीर्यवान् अभिवृष्टस्ततस्तत्र बभौ पुष्पमयो हरिः योजनानां शतं श्रीमान् स्थित्वा अप्युत्तमविक्रमः अनिश्वसन् कपिस्तत्र न ग्लानिमदि गच्छति शतान्यहं योजनानां क्रमेयं सुबु सुबहून्वपि बहून्यपि किं पुनः सागरस्यान्तं संख्यातं शतयोजनं स तु वीर्यवतां श्रेष्ठः प्लवतामपि शोचोत्तमः जगाम वेगवान् लंकां लङ्घयित्वा महोदधिं शाद्वलानि च नीलानि गन्धवन्ति वनानि च मधुमन्ति च मध्येन जगामनगवन्ति च शैलांशतरुसञ्छन्नान् वनराजीश्च पुष्पिताः अभिचक्राम तेजस्वी हनुमान् प्लवगर्षभः स तस्मिन् न चले तिष्ठन् वनान् युपवनानि च स नगाग्रे स्थितां लंकां ददर्श पवनात्मजः सरलान् कर्णिकारांश कर्जूरांश सुपुष्पितान् प्रियालान् मुचिलिन्दांश कुटजान् केतकानपि प्रियङ्गुन् गन्धपूर्णांश नीपान् सप्तचदांस्तथा असनान् कोविदारांश कोविदारांश करवीरांश पुष्पितान् पुष्पभारनिबद्धांश तथा मुकुल मुकुलितानपि पादपान् विहगाकीर्णान् पवनान् धूत मस्तकान् हंसकारण्डवाकीर्णा वापि पद्योत्पलावृताः पद्मोत्पलावृताः आक्रीडान् विविधान् रम्यान् विविधांश जलाशयान् सन्ततान् विविधैर्वृक्षैः सर्वर्तुल फलपुष्पितैः उद्यानानि च रम्याणि ददर्श कपि कुञ्जरः समासाद्य च लक्ष्मीवाल्लङ्कां रावणपालितां परिस्वाभिः सपद्माभिः सोत्पलाभिरलङ्कृतां सीतापहरणातेन रावणेन सुरक्षितां समन्ताद् विचराद्भिश्च राक्षसैरुग्रदन्वभिः काञ्चनेनावृतां रम्यां प्राकारेण महापुरीं गृहेश्च गिरिसङ्काशैः शारदाम्बुदसन्निभैः पाण्डुराभिः प्रतोलीभिर् उच्चाभिरभिसंवृताम् अट्टालकशताकीर्णां पताकाध्वजशोभितां तोरणैकाञ्चनैर्दिव्यैर्लतापाङ्किविराजितैः ददर्श हनुमान् लंकां देवो देवपुरीमिव गिरिमूर्ध्नि स्थितां लंकां पाण्डुरैर्भवनैः शुभैः ददर्श स कपिः श्रीमान् पुरीमाकाशगामिव पालितां राक्षसेन्द्रेण निर्मितां विश्वकर्मणां प्लवमानामिवाकाशे ददर्श हनुमान् कपिः प्राकार जगणां विपुलाम्बुवनाम्बरां शतग्निशूलकेशान्ताम् अट्टालकावतंसकाम्
मनसेव कृतां लंकां निर्मितां विश्वकर्मणां द्वारमुत्तरमासाद्य चिन्तयामास वानरः कैलासनिलयप्रख्यां प्रख्यम् आलिकन्तमिवाम्बरं ध्रियमानमिवाकाशाम् उच्छ्रितैर्भवनोत्तमैः सम्पूर्णां राक्षसैर्घोरैः नागैर्भोगवतीमिव अचिन्त्यां सुकृतां स्पष्टां कुबेराद्युषितां पुरां दंष्ट्रुभिर्बहुभिः शूरैः शूलपट्टिशपानिभिः रक्षितां राक्षसैर्घोरैः गुहामाशीविषैरिव तस्याश्च महतीं गुप्तिं सागरं च निरीक्ष्य सः रावणं च रिपुं घोरं चिन्तयामास वानरः आगत्यापीह हरयो भविष्यन्ति निरर्थकाः न हि युद्धेन वै लङ्का शक्या जेतुं सुरैरपि इमां त्वविषमां लङ्कां दुर्गां रावणपालितां प्राप्यामि सुमहाबाहुः किं करिष्यति राघवः अवकाशो न साम्नस्तु राक्षसेष्वभिगम्यते न दानस्य न भेदस्य नैव युद्धस्य दृश्यते चतुर्णामेव हि गतिर्वानराणां तरस्विनां वालिपुत्रस्य नीलस्य मम राज्ञश्च धीमतः यावञ्जानामि वै देहीं यदि जीवति तत्रैव चिन्तयिष्यामि दृष्ट्वा तां जनकात्मजां ततः स चिन्तयामास मुहूर्तं कपिकुञ्जरः गिरिशृङ्गे स्थितस्तस्मिन् रामस्याभ्ययुदयं ततः अनेन रूपेण मया न शक्या रक्षसां पुरी प्रवेष्टुं राक्षसैः गुप्ता क्रूरैर्बलसमन्वितैः महौजसो महावीर्या बलवन्तश्च राक्षसाः वञ्चनीया मया सर्वे जानकीं परिमार्गतां लक्ष्यालक्ष्येण रूपेण रात्रौ लङ्गापुरी मया प्राप्तकालं प्रवेष्टुं मे कृत्यं साधयितुं महत् तां पुरीं तादृशीं दृष्ट्वा दुरादर्शां सुरासुरैः हनुमान् चिन्तयामास विनिश्वस्य मुहुर्मुहुः केनोपायेन पश्येयं मैथिलीं जनकात्मजाम् अदृष्टो राक्षसेन्द्रेण रावणेन दुरात्मना न विनश्येत् कथं कार्यं रामस्य विदितात्मनः एकामेकस्तु पश्येयं रहिते जनकात्मजां भूताश्चात्ता विनश्यन्ति देशकालविरोधिताः विक्लवं दूतमासाद्य तमः सूर्योदये यथा अर्थानर्थान्तरे बुद्धिर्निश्चितापि न शोभते गातयन्तीह कार्याणि दूता पण्डितमानिनः न विनश्येत् कथं कार्यं वैक्लव्यं न कथं भवेत् लङ्घनं च समुद्रस्य कथं नु भवेद्धृता वृतां मयि दृष्टे तु रक्षोभिः रामस्य विदितात्मनः भवेद्व्यर्थमिदं कार्यं रावणानर्थमि इच्छतः नहि शक्यं क्वचित् स्थातुम् अविज्ञातेन राक्षसैः अपि राक्षसरूपेण किमु तान्येन केनचित् वायुरप्यत्र न ज्ञातश्चरोदिति मतिर्मम न ह्यात्रा विदितं किञ्चिद् रक्षसां भीमकर्मणाम् इहागं यदि तिष्ठामि स्वेन रूपेण संवृतः विनाशम् उपयास्यामि भर्तुर्रते अतश्च हास्यति तदहं स्वेन रूपेण रजन्यां ह्रस्वतां गतः लङ्कामभिपतिष्यामि राघवस्यार्थसिद्धये
रावणस्य पुरीं रात्रौ प्रविश्य सुदुरासदां प्रविश्य भवनं सर्वं द्रक्ष्यामि जनकात्मजाम् इति निश्चित्य हनुमान् सूर्यास्तमयम् कपिः आचकाङ्क्षे तदा वीरो वैदेह्या दर्शनोत्सुकः सूर्ये चास्यं गते रात्रौ देहं संक्षिप्य मारुतिः वृषदंशक मात्रोत बभूवाद्भुत दर्शनः प्रदोषकाले धनुमां तूर्ण मुत्पत्य वीर्यवान् प्रविवेश पुरीं रम्यां प्रविभक्त महापतां प्रासादमालावितताम् स्तंभैः काञ्चन सन्निभैः शातकुम्भ निभैर्जालैर् गन्धर्वनगरोपमाम् सप्तशो सप्त भौमाष्ट भौमैश्च सददर्श महापुरीं स्थलैः स्फटिक कसं कीर्णैः कार्तस्वरभि विभूषितैः वैदूर्य मणिचित्रैश्च मुक्ता जाल विभूषितैः तैस्तैः शुशुभिरे तानि भवनान्यत्र रक्षसां काञ्चनानि विचित्राणि तोरणानि च रक्षसा लङ्कामुद्योतम यामासुः सर्वतः समलङ्कृताम् अचिन्त्यामद्भुताकाराम् दृष्ट्वा लङ्का महाकपिः आसीद्विषण्णो हृष्टश्च वैदेह्य दर्शनोत्सुकः पाण्डुराविद्ध विमानमालिनीं महार्ह जाम्बूनदजालतोरणां यशस्विनीं रावणबाहुपालितां क्षपाचरैर्भीमबलैः सुपालितां चन्द्रोऽपि साचित्य मिवास्य कुर्वस् तारागणैर्मध्यगतो विराजन् ज्योत्स्नावितानेन वितत्य लोकान् उत्तिष्ठतेनेक सहस्र रश्मिः शङ्खप्रभं क्षीरमृणाल वर्णम् उद्गच्छमानं व्यवभासमानं ददर्श चन्द्रं स कपि प्रवीरः प्राप्लोयमानं सरसीव हंसम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे द्वितीयः सर्गः।